Shrimatre Namaha. Welcome to my channel Slokas by Devasena. In the series of Slokas, in this particular episode, I'll be chanting Shri Lalita Sahasranama Stotra Nyasam. Shri Lalita Sahasranama Stotram Nyasam. अस्य श्रीललिता दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य वशिन्यादिवाग्देवता ऋषयः अनुष्टुप् छन्दः श्रीललिता परा भट्टारिका महात्रिपुरसुन्दरी देवता ऐं बीजं क्लीं शक्तिः सौः कीलकं मम सर्वाभीष्टफलसिद्ध्यर्थे जपे विनियोगः।